सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी दुर्गा देवी नमोऽस्तुते। सर्वरूपमयी देवी सर्वं देवीमयं जगत् अतोऽहं विश्वरूपां त्वां नमामि परमेश्वरी। शिवा धूमा रमा शक्तिरनन्ता निष्कलामला शान्ता माहेश्वरी नित्या शाश्वता परमा क्षमा अचिन्त्या केवलानन्ता शिवात्मा परमात्मिका अनादिरव्यया शुद्धा सर्वज्ञा सर्वदा एकानेकविभागस्था मायातीता सुनिर्मला महामाहेश्वरी सत्या महादेवी निरञ्जना काष्ठा सर्वान्तरस्थापि चिच्छक्तिश्चात्रिलालिता सर्वा सर्वात्मिका विश्वा ज्योतिरूपाक्षरामृता शान्ता प्रतिष्ठा सर्वेषां निवृत्तिरमृता प्रदा व्योममूर्ति व्योमसंस्था व्योमाधारा चिदातुला अनादिनिधना मोघा कारणात्मा कलाकुला ऋतु प्रथमजानाभिरमृतात्मा समाश्रया प्राणेश्वर प्रिया नम्या महामहिषघातिनी प्राणेश्वरी प्राणरूपा प्रधाना पुरुषेश्वरी सर्वशक्ति कला कामा महेशेष्ट विनाशिनी सर्वकार्य नियन्त्री च सर्वभूतेश्वरेश्वरी अङ्गदादिधरा चैव तथा मुकुटधारिणी सनातनी महानन्दा काशयोनिस्तथोच्यते चित्प्रकाशस्वरूपा च महायोगेश्वरेश्वरी महामाया सुदुष्पारा मूलप्रकृतिरीशिका संसारयोनिः सकला सर्वशक्तिसमुद्भवा संसारपारदुर्वारा दुर्निरीक्षा सुरा सदा प्राणशक्तिश्च सेव्या च योगिनी परमाकला महाविभूतिर्दुर्दर्शा मूलप्रकृतिसम्भवा अनाद्यनन्त विभवा परार्था पुरुषारणी सर्वस्थित्यन्तकृच्छैव सुदुर्वाच्या दुरत्यया शब्दगम्या शब्दमाया शब्दाख्यानन्दविग्रहा प्रधान पुरुषातीता प्रधान पुरुषात्मिका पुराणे चिन्मया पुंसा विष्कला पुष्टिरूपिणी पूतान्तरस्था कूटस्था महापुरुषसञ्चिता जन्म मृत्यु जरातीता सर्वशक्तिस्वरूपिणी वाञ्छा प्रदानवच्छिन्ना प्रधानानुप्रवेशिनी क्षेत्रज्ञा चिन्त्यशक्तिस्तु प्रोच्यते व्यक्तलक्षणा मलाववर्जितानादि माया कृतयतत्रिका प्रीतिश्च प्रकृतिश्चैव गुहावासा तथोच्यते महामाया नगोत्पन्ना तामसी च ध्रुवा तथा व्यक्ता व्यक्तात्मिका कृष्णा रक्ता शुक्ला च कारणा प्रोच्यते कार्यजननी नित्या प्रसवधर्मिणी सर्गप्रलयमुक्ता च सृष्टिस्थित्यन्तधर्मिणी ब्रह्मगर्भा चतुर्विंशा स्वरूपा पद्मवासिनी अच्युताह्लादिका विद्युर्ब्रह्मयोनिर्महालया महालक्ष्मी समुद्भावा भावितात्मा महेश्वरी महाविमानमध्यस्था महानिद्रा सकौतुका सर्वार्थधारिणी सूक्ष्मा ह्यमित्था परमार्थदा अनन्तरूपानन्तार्था तथा पुरुषमोहिनी अनेकानेकहस्ता च कालत्रया विवर्जिता ब्रह्मजन्माहरप्रीता मतिर्ब्रह्मा शिवात्मिका ब्रह्मेश विष्णु सम्पूज्या ब्रह्माख्या ब्रह्मसञ्जिता व्यक्ता प्रथमजा ब्राह्मी महारात्रिः प्रकीर्तिता ज्ञानस्वरूपा वैराग्यरूपा कैश्वर्यरूपिणी धर्मात्मिका ब्रह्ममूर्ति प्रतिश्रुता कुमर्थिका अपान्योनि समम्भूता मानसी तत्त्वसम्भवा ईश्वरस्य प्रिया प्रोक्ता शङ्करार्धशरीरिणी। भवानी चैव रुद्राणी महालक्ष्मीस्तथाम्बिका महेश्वरः समुत्पन्ना भुक्तिमुक्तिप्रदायिनी सर्वेश्वरी सर्ववन्द्या नित्यमुक्ता सुमानसा महेन्द्रोपेन्द्र नमिता शाङ्करी शानुवर्तिनी ईश्वरार्धासनगता महेश्वरपतिव्रता संसारशोषिणी चैव पार्वती हिमवत्सुता परमानन्ददात्री च गुणाख्या योगदा तथा ज्ञानमूर्तिश्च सावित्री लक्ष्मी श्रीकमला तथा अनन्दगुणगम्भीरा ह्युरो नीलमणिप्रभा सरोजनिलया गङ्गा योगी ध्येया सुरार्दिता सरस्वती सर्वविद्या जगज्ज्येष्ठा सुमङ्गला वाग्देवी वरदा वर्या कीर्तिः सर्वार्थसाधिका वागीश्वरी ब्रह्मविद्या महाविद्या सुशोभना ग्राह्यविद्या वेदविद्या धर्मविद्यात्मभाविता स्वाहा विश्वम्भरा सिद्धिः साध्या मेधा धृतिः कृतिः सुनीतिः संस्कृतिश्चैव कीर्तिता नरवाहिनी पूजा विभाविनी सौम्या भोग्य भोगदायिनी शोभावती शाङ्करी च लोला माला विभूषिता परमेष्ठी प्रिया चैव त्रिलोकी सुन्दरी मता नन्दा सन्ध्या कामधात्री महादेवी सुसात्विका महामनीषदर्पत्नी पद्ममाला विचित्र मुकुटा रामा कामदाता प्रकीर्तिता पीताम्बरधरा दिव्या विभूषणा विभूषिता दिव्याख्या सोमवदना जगत्संसृष्टिवर्जिता निर्यन्ता तन्त्रवाहस्था नन्दिनी रुद्रकालिका आदित्यवर्णकौमारी मयूरवरवाहिनी पद्मासना गता गौरी महाकाली सुरार्चिता अदिति नियता रौद्री पद्मगर्भा विवाहना विरूपाक्षाकी शिवाः गुहापुरनिवासिनी महाफला नवत्याङ्गी कामरूपा भास्वद्रूपा मुक्तिदात्री प्रणक्लेशभञ्जना कौशिकी गौमिनी रात्रि श्रीदशाली विनाशिनी बहुरूपा सुरूपा च विरूपा रूपवर्जिता भक्ता शीशमना भव्या भव भाव विनाशिनी सर्वज्ञाना परिताङ्गी सर्वासुरविमर्दिका पिकसवनी सामगीता भवङ्का निलया प्रिया दीक्षा विद्याधरी दीपा महेन्द्राहितपातिनी सर्वदेवा मया दक्षा समुद्रान्तरवासिनी अकलङ्का निराधारा नित्यसिद्धा निरामया कामधेनुर्बृहद्गर्भा धीमती मौननाशिनो निःसङ्कल्पा निरातङ्का विनया विनयप्रदा ज्वालामाला सहस्राढ्या देवदेवी मनोमया सुभगा सुविशुद्धा च वसुदेव समुद्भवा महेन्द्रोपेन्द्र भागिनी भक्ति गम्या परावरा ज्ञानजेया परातीता वेदान्त विषयामति दक्षिणादाहिका दह्या सर्वभूता हृदि स्थिता योगमाया व्यूहा मोहागरीयसी सन्ध्या सर्वसमुद्भूता ब्रह्मवृक्षाश्रयादितिः बीजाङ्कुर समुद्भूता महाशक्ति महामतिः ख्यातिः प्रज्ञावती संज्ञा महाभोगेन्द्रशायिनी हिङ्कृतिः शङ्करी शान्तिर्गन्धर्वगणसेविता विश्वानरी महाशूरा देवसेना भवप्रिया महारात्रि परानन्दा शची दुःस्वप्ननाशिनी इत्या जया जगद्धात्री दुर्विज्येया सुरूपिणी गुहाम्बिका गणोत्पन्ना महापीठा मरुत्सुता अव्यवाहा भवानन्दा जगद्योनि प्रकीर्तिता जगन्माता जगन्मृत्युर्जरातीता च बुद्धदा सिद्धिदात्री रत्नगर्भा रत्नगर्भाश्रया परा दैत्यहन्त्री स्वेष्टदात्री मङ्गलैका सुविग्रहा पुरुषान्तर्गता चैव समाधिस्था तपस्विनी दिविस्थिता त्रिनेत्रा च सर्वेन्द्रिया मनाकृति सर्वभूतहृदिस्था च तथा संसारतारिणी विद्या ब्रह्मा विद्या च महालीला प्रकीर्तिता ब्राह्मणी बृहती ब्राह्मी ब्रह्मभूताहारिणी हिरण्मयी महादात्री संसार परिवर्तिका। सुमालिनी सुरूपा च भास्विनी धारिणी तथा उन्मूलिनी सर्वसमा सर्वप्रत्ययसाक्षिणी सुसौम्या चन्द्रवदना ताण्डवा सप्तमानसा सत्यसृष्टिकरी शुद्धा मलत्रय विनाशिनी जगत्त्रयी जगन्मूर्ति स्त्रीमूर्तिरमृताश्रया विमानस्था विशोका च शोकनाशिन्यनाहता हेमकुण्डलिनी काली पद्मवासा सनातनी सदा कीर्ति सर्वभूतशया देवी सतां प्रिया ब्रह्ममूर्ति कला चैव कृत्तिका पञ्चमालिनी व्योमकेशा क्रिया शक्तिरिच्छा शक्ति परागतिः क्षोभिका खण्डिका भेद्या भेदा भेदा विवर्जिता अभिन्ना भिन्न संस्थाना वंशिनी वंशधारिणी गुह्यशक्तिर्गुह्यतत्त्व सर्वदा सर्वतोमुखी भगिनी च निराधारा निराहारा प्रकीर्तिता निरङ्कुशा पदोद्भूता चक्रहस्ता विशोधिका सहविणी पद्मसम्भेदकारिणी परिकीर्तिता परावर विधानज्ञा महापुरुषपूर्वजा परावरज्य विद्या च विद्युज्जिह्वाजिताश्रया विद्यामयी सहस्राक्षी सहस्रवदनात्मजा सहस्ररश्मिसत्त्वस्था महेश्वर पदाश्रया ज्वालिनी सन्मया व्याप्ता चिन्मया पद्मभेदिका महाश्रया महामन्त्रा महादेवा मनोरमा व्योमलक्ष्मी सिंहरथा चेकितानामितप्रभा विश्वेश्वरी भगवती सकला कालहारिणी सर्वविद्या सर्वभद्रा गुह्या गूढा गुहारिणी हृदया योगधात्री च गंगा विश्वेश्वरी तथा कामदा कनका कान्ता कञ्चगर्भा प्रभा तथा पुण्यदा कालकेशा च भोक्त्री पुष्करिणी तथा सुरेश्वरी भूतिदात्री भूतिभूषा प्रकीर्तिता पञ्चब्रह्मा समुत्पन्ना परमार्थार्थविग्रहा वर्णोदया भानुमूर्तिर्वाग्विज्येया मनोजवा मनोहरा मनोहरसा तामसी वेदरूपिणी वेदशक्तिर्वेदमाता वेदविद्या प्रकाशिनी योगेश्वरेश्वरी माया महाशक्तिर्महामयी विश्वान्तस्था वियन्मूर्तिर्भार्गवी सुरसुन्दरी सुरभिनन्दिनी विद्यानन्दगोपतनुर्भवा भारती परमानन्दा परावरा विभेदिका सर्वप्रहरणोपेता काम्या कामेश्वरेश्वरी अनन्तानन्द विभवा हृल्लेखा कनकप्रभा कुष्माण्डा धनरत्नाढ्या सुगन्धा गन्धदायिनी त्रिविक्रमा पदोद्भूता चतुरास्या विहोदया सुदुर्लभा धनाक्षा धनाध्यक्षा धन्या पिङ्गललोचना शान्ता प्रभा स्वरूपा च पङ्कजायतलोचना इन्द्राक्षी हृदयान्तस्था शिवा माता च सत्क्रिया गिरिजा च सुगूढा च नित्यपुष्टा निरन्तरा दुर्गा कात्यायनी चण्डी चन्द्रिका कान्तविग्रहा हिरण्यवर्णा जगति जगन्यन्त्र प्रकर्तिका मन्दरानि निवासा च शारदा स्वर्णमालिनी रत्नमाला रत्नगर्भा व्युष्टिर्विश्वप्रमाथिनी पद्मानन्दा मन्दनिभा नित्यपुष्टा कृतोद्भवा नारायणी दुष्टशिक्षा सूर्यमाता वृषप्रिया महेन्द्रा भागिनी सत्या सत्यभाषा सुकोमला वामा च पञ्चतपसा वरदात्री प्रकीर्तिता वाच्या वर्णेश्वरी विद्या दुर्जया दुरतिक्रमा कालरात्रि महावेगा वीरभद्रा प्रिया हिता भद्रकाली जगन्माता भक्तानां भद्रदायिनी कराला पिङ्गलाकारा कामभेत्री महामना यशस्विनी यशोधरा च षडध्व परिवर्तिका शङ्खिनी पद्मिनी सङ्ख्या साङ्ख्ययोगा प्रवर्तिका चैत्रादिर्वत्सरारूढा जगत्सम्पूर्णीकृता शुम्भग्नि खेचराराध्या कम्बुग्रीवावलीडिता खगारूढा महेश्वर्या सुपद्मनिलया तथा विरक्ता गरुडस्था च जगति हृद्गुहाश्रया शुम्भादिमथना भक्ता हृद्गह्वरनिवासिनी जगत्त्रयायणी सिद्ध सङ्कल्प कामदा तथा सर्वविज्ञानदात्री च अनल्पकल्मषहारिणी। दुष्ट दुष्ट प्रक्षक सतम् तत्सदाष्टालोक संव्यक्ता तुष्टि पुष्टि क्रियावती विश्वा महेश्वरी चैव भुक्ति मुक्ति प्रदायिनी शिवा धृता लोहिताक्षी सर्वमाला विभूषणा निरानन्दा त्रिशूलासि धनुर्बाणादिधारिणी अशेषध्येय मूर्तिश्च देवतानां च देवता वराम्बिका गिरे पुत्री निशुम्भ विनिपातिनी सुवर्ण वर्ण सीता अनंत वर्णा सदा शाङ्करी शान्त हृदया अहोरात्र विधायिका विश्वगोप्त्री गूढरूपा गुणा गुणा च गार्ग्य च गौरी शाकम्भरी सत्य सन्ध्या सन्ध्यात्रयकृता सर्वपाप विनिर्मुक्ता सर्वबन्ध विवर्जिता सांख्ययोग समाख्याता अप्रमेया मुनीडिता विशुद्ध सुकुलोद्भूता बिन्दुनाद समादृता शम्भुवामाङ्कया।